परमात्मने नमः श्रीमद्भगवद्गीता अतः सप्तमोऽध्यायः श्रीभगवानुवाच मय्यासक्तमनाः पार्थ योगैर्जन्मदाश्रयः असंशयं समग्रं मायता ज्ञाससि तच्छृणु ज्ञानन्तेऽहं सविज्ञानाम् इदं वक्ष्याम्यशेषतः यज्ञात्वानेह भूयोऽन्यज्ञातव्यमवशिष्यते मनुष्यानां सहस्रेषु कश्चिद्यततिसिद्धये यततामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः भूमिरापो नलो वायुखं मनो बुद्धिरेव च अहंकार इतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपदारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरन्नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मीशसि सूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषन्नृषु पुण्यो गन्धः पृथिव्याञ्च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतैञ्चाहं कामरागविवर्जितम् धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ एचैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहन्तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नरादमाः मायया प्रहृतज्ञानासुरं भावमाश्रिताः चतुर्विधा भजन्ते माय जनासुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्तार्ती ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽत्यर्थम् अहं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम्
श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो